श्री विष्णु सहस्रनाम स्तोत्रम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ अथ सकल सौभाग्यदायक श्री विष्णु सहस्रनाम स्तोत्रम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अस्य द्विरधवक्त्राद्या परिषद्या परः सतं विघ्नं निघ्नन्तीं सततं विश्वक्सेनं त्रमासये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रं कल्मषं पराशरात्मजं वन्दे सुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। अस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमैकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मचन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सहतोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यन् च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्रह्माणं सर्वधर्माज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्।
एकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरचेन्नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिमासा हृदयं तस्य शान्तर्थे विनियोज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् पूर्वन्यासः श्रीवेदव्यास उवाच ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनः सषष्ठी शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रिति कीलकम् सारङ्गधन्वा गदाधर इत्यास्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिमासा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम स्तोत्रपाठे विनियोगः।
अथ न्यासः। ॐ शिरसि वेदव्यासऋषये नमः। मुखे अनुष्टुप छन्दसे नमः। हृदि श्रीकृष्ण परमात्मदेवताय नमः। गुहे अमृतांशुद्भवो भानुरिति बीजाय नमः। पादयोर्देवकी नन्दनः सषष्ठी शक्तये नमः। सर्वाङ्गे शङ्खभिन्नन्दकी चक्रिति कीलकाय नमः। करसम्पुटे मम श्रीकृष्ण प्रीत्यर्थे जपे विनियोगाय नमः। इति ऋषयादिन्यासः। अथ करन्यासः। ॐ विश्वं विष्णुर्वषट्कार इत्यङ्गुष्ठाभ्यां नमः। अमृतांशुद्भवो भानुरिति तर्जनीभ्यां नमः। ब्राह्मण्यो ब्रह्मकृत्योति मध्यमाभ्यां नमः। सुवर्णबिन्दुरक्षोभ्य इत्यनामिकाभ्यां नमः। निमिषो निमिषः शर्गवीति कनिष्ठिकाभ्यां नमः। रथाङ्गपाणिरक्षोभ्य इति करतल करपृष्ठाभ्यां नमः। इति करन्यासः। अथ खड्गन्यासः। ॐ विश्वं विष्णुर्वषट्कार इति हृदयाय नमः। अमृतांशुद्भवो भानुरिति शिरसे स्वाहा। ब्रह्मण्यो ब्रह्मकृत्योति शिखाय वसट। सुवर्णबिन्दुरक्षोभ्य इति कवचाय हुम्। निमिषो निमिषः शर्गवीति नेत्रयाय वसट। रथाङ्गपाणिरक्षोभ्य इत्यस्त्राय फट्। इति खड्गन्यासः। श्रीकृष्ण प्रीत्यर्थे विष्णोर्दिव्यसहस्रनाम जपमहं करिष्ये इति संकल्पः। ॐ अथ ध्यानम्। क्षीरोदन्वता प्रदेशे शुचिमणि विलसत्सकेतैर्मौक्तिर्कानां मालाल्कृप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः। शुभ्रैर्भैर्दभैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भुवः पादो यस्य नाभिर्वियदसुरलिनश्चन्द्र
सूर्योर्च नेत्रे कर्णावासाः शिरो धौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तःस्थं यस्य विश्वं सुरनर खग गोभोगी गन्धर्वः दैत्ये चित्रं रम्यते तं त्रिभुवं वपशुं विष्णुमिसं नामानि विष्णुमिसं नमामि चित्रं रम्यते तं त्रिभुवं वपशुं विष्णुमिसं नमामि ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गकौस्तुभवसिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्ख चक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षः स्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां परिजातस्य हेमसिंहासनोपरि आसीनमम्बुदशां मायाताच्छमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये स्तोत्रम् हरि ॐ नमो भगवते वासुदेवाय नमः ॐ विश्वं विष्णुवषट्कारो भूतभव्यभवत्प्रभु भूतकृत् भूतभृत् भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः स्वर्वः शिवः स्थाणुभूतादिनिधि अव्ययः सम्भवो भावनो भर्ता प्रभवः
प्रभु ईश्वरः स्वयंभूः शम्भुः आदित्यः पुष्कराक्षो महास्वनः अनादि निधनो धाता विधाता धातुरुत्तमम् अप्रेमेयो ऋषिकेशः पद्मनाभो अमर प्रभु विश्वकर्मा मनुस्त्वष्टा अविष्टः स्थविरो ध्रुवः आग्रह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्धनः प्रभूतः त्रिककुभ धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदना ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिः अच्युतः वृषाकपिः अमेयात्मा सर्वयोगविनिश्रितः वशुः वशुमनः सत्यं समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनि शुचिश्रवः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानु विश्वकसेनो जनार्दनः वेदो वेदविद् अवङ्ग्यो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्टः चतुर्भुजः भाजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिर्पुनर्वसु उपेन्द्रो वामनः प्राशुः अमोघः शुचिर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी विरह माधवो मधु अति इन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दा
प्रजापतिः मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषः सृग्वी वाचस्पतिः उदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जहन्नु नारायणो नरः असंख्येयो अप्रेमेयात्मा विशिष्ट शिष्ट कृतशुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः सिपि विश्रः प्रकाशनः ओजः तेजो द्युतिधरः प्रकाश आत्मा प्रतापनः हृदः स्पष्टाक्षरो मन्त्रः चन्द्रासु भास्करः द्युतिः अमृतांशोद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यः भवत्नाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगादिकृतयुगावर्तो मेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टः शिष्टेः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धरो धुर्यो वरदो वायुवाहनः वाश
वसुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षि ऋद्धो वृद्धात्मा महाछो गरुडध्वज अतुलः शरभो भीमः समयज्ञो हर्विहरि सर्वलक्षण्यो लक्ष्मीवान् समित्युञ्जयः विच्छरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानः सानदो ध्रुवः पररद्विपरं स्पष्ट तुष्टः पुष्टः शुभेच्छरः रामो विरामो विरजो मार्गो नेयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्रवदक्षिणः विस्तारः स्थावरः स्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधना अनिर्विडस्थविष्टो अभूर्धर्मो युपो महासखा नक्षत्रनिमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेध्यश्च क्रतुः शन्तं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभधर्मकृत् धर्मी सच्छरम् अच्छरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः
गभस्थिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितोर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरजितः पुरुषोत्तमः विनयो जयः सत्यसन्ध्यो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिक्षयोऽन्तकः अजो महार्ह स्वभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपद स्त्रीदशाध्यक्षो महाशृङ्ग कृताङ्कृतः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्रः गदाधरः वेदः स्वाङ्गो अजितः कृष्णो दृढः सङ्कर्षणो अच्युतः वरुडो वारुडो वृक्षः पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु कतिसत्तमः तुन्धन्वाखण्डपरशुर्दारुणो द्रविडभद्रः दिवि सप्रिकः सर्वदिक्या व्यासो वाचस्पति अयोनिजः त्रिमासा सामगः साम निर्वाणं भेषजम्भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपितोर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत्शिवः श्रीवत्सवच्छाः श्रीवासः श्रीपति श्रीमताम्बरः श्रीदाशिषः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतः चाक्षुर्निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः
प्राचीर्समानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशव्यपुर्विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्वयः स्वप्रियः श्रोतं स्तुतिस्त्रोतारणप्रियः पूर्णः पूरयिता पूर्यः पूर्यकीर्तिरनामयः मनोजवस्थितकरो वशुरेता वशुप्रदः वशुप्रदो वासुदेवो वसुर्सुम्ना हविः सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु नीलयो अनलः दर्पः दर्पदो दृप्तो दूर्धो अथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सत्मूर्तिः सताननः एको नैकः सवः कः किं यत् तत्तपदनुत्तमं लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः सुवर्णो वाणो हेमाङ्गो वराङ्ग चन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरः चलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रवृताम्बरः प्रगहो निर्गहो व्यग्रो नेकशृङ्गो गजाग्रः तेजो वृषोद्युतिधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रगहो निग्रहो व्यग्रो नैकशृङ्गो गजाग्रः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो अनिवृत्तात्मा दुर्जय
दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंग सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहरो महावर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः नग्रोधो औदुम्बरो अस्वस्थः चाडुरान्द्रनिषूदनः सहस्रार्ची सप्तजिह्वः सप्तधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृत भयनाशनः आडुर्बृहत् कृशास्थूलो गुणभृन्निः गुणो महान् अधित्रः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अर्ह प्रियकृतप्रीतिवर्धनः विहाय सगति ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्वीणः सदा मर्षि लोकधिष्ठानमद्भुतः सनातनातमः कपिलः कपिर्व्ययः सनातनतमः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आराध्र कुण्डली चक्री विक्रमूरिजित शासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरा पेशलो दाक्षो दक्षिण क्षमिणाम्बरः विद्वत्तमो वित्तभयः पुण्यश्रवणकीर्तनः
कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारच्छडः सन्तो जीवन पर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्यु भयापः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादि भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादिः भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञभुक् यज्ञसाधनः यज्ञानकृत् यज्ञुह्या मन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिसः पापनाशनः शङ्खबृन्नन्दकी चक्री सारङ्गधन्वा गदाधरा रथाङ्ग पाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी शाङ्ग्री शङ्खी चक्री च नन्दकी श्रीमान् नारायणोर्विष्णुर्वासुदेवो अभिरक्षतु श्रीवासुदेवो अभिरक्षतु ॐ नमः इति उत्तरन्यासः भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितम् य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात्तिकी चित्सोऽमुत्थेह च मानवः वेदान्तको ब्राह्मणस्थाक्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः सा च क्षूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयादर्मर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय शुचिस्तदग्धमानसः सहस्रं वासुदेवस्य
नाम्नामेत प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति उत्तमम्। न भयं कचिदाप्नोति वीर्यं तेजश्च विदन्ति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्यते भीतस्तु मुच्येत्पान्न आपदः। दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानां शुभं विद्यते कचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते। इमं स्वं धियानः श्रद्धा भक्ति समन्वितैः युज्येतां सुखशान्ति श्रीधृति स्मृतिकीर्तिभिः। न क्रोधो न च मार्तस्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। दाहसचन्द्राकर्णछत्राखं दिशो भूर्महोदहि वासुदेवस्य वीर्येण विधितानि महात्मनः। ससुरासुरगन्धर्वं सयछोरगराक्षसं जगदवसे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वगमानामाचारः प्रथमं परिकल्पयते आचारप्रभो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः। इमं त्वं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च।
विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम भक्तानां नुरक्तानां पात्रा भव जनार्दन। श्री भगवान उवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयः। ॐ नमः इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। श्रीवासुदेव नमोऽस्तुते। ॐ नमः इति। पार्वत्य उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठयते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नमः इति। ब्रह्मोवाच नमोऽस्त्वन्ताय सहस्रमूर्तये सहस्रपादाशिशिरोरुवावहे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। सहस्रकोटि युगधारिणे नमः। ॐ नमः इति। ॐ तद्दिति श्रीमहाभारते शतसाहस्र्यां संहितायां वैशेषिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णु दिव्यसहस्रनाम स्तोत्रम्। संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूर्तिर्धुर्वानीतिर्मतिर्मम। श्रीभगवान उवाच अनन्या चिन्तयन्तो मां ये जनाः
पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्तारः विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। नारायणायेति समर्पयामि इति श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम् सम्पूर्णम्। हरि ओम तत्सत्। हरि ओम तत्सत्।